सर्वेभ्यो नमो नमः। मम नाम जया अवस्थी। अहं केन्द्रीय संस्कृत विश्वविद्यालये भोपाल परिसरे शास्त्री द्वितीयवर्षकक्षायां पठामि। अद्य मम विषयः रूपक। अद्य अहं रूपकस्य विषये किञ्चित् वक्तुम् इच्छामि, त्रुटयः क्षम्यताम्। 10 रूपकाणि। केचित् नाटकमथ प्रकरणं भाणव्यायोग समवकार डिमः ईहा मृगाङ्कवीथ्यः प्रहसनम् इति रूपकाणि 10 इति। नाटकस्य ख्यातं वृत्तं भवति। 5 सन्धयः भवन्ति। 5तः 10 पर्यन्त अङ्काः भवेयुः। नाटकस्य नायकः धीरोदात्तः, दिव्यः अदिव्यः, दिव्यादिव्यश्च भवति। नाटके शृङ्गारवीररसश्च भवति। एतस्य उदाहरणम् अभिज्ञानशाकुन्तलम् अस्ति। प्रकरणे लौकिकं वृत्तं भवति। 5 सन्धिः भवति और 5तः 10 पर्यन्त अङ्काः भवेयुः। प्रकरणस्य नायकः धीरप्रशान्तः, विप्रः, अमात्यः, वणिकः तथा शृङ्गाररसः च भवति। एतस्य नायिका कुलजा वैश्या भवति और एतस्य उदाहरणं मृक्षकटिकम् अस्ति। भाणस्य वृत्तं कल्पितं वृत्तं, सन्धि मुखं निर्वहणं सन्धि भवति। 1 अङ्कः भवेयुः। बिटः पण्डितः च नायकः भवति। शृङ्गारः वीररसश्च भवति। एतस्य उदाहरणं लीला मधुकरः अस्ति। व्यायोगे ख्यातं वृत्तं भवति। मुखं प्रतिमुखं निर्वहणं सन्धि भवति। 1 अङ्कः अस्ति। धीरोदात्तः नायकः तथा हास्यशृङ्गारः हास्यवर्जितः च रसः भवति। एतस्य विशेषता कैशिकी वृत्तिरहिता। एतस्य उदाहरणं सौगन्धिकं हरणम् अस्ति। समवकारे ख्यातं देवासुराश्रयं वृत्तं भवति। मुखं प्रतिमुखं गर्भः निर्वहणं सन्धि। 3 अङ्काः। 12 नायकाः उदात्ताः देवमानवाः वीररसः। 13 वीथ्याङ्गानि। त्रिशृङ्गारः, त्रिकपटः, त्रिविद्रुवः एतस्य विशेषता अस्ति। एतस्य उदाहरणं समुद्रमथनं। डिमे ख्यातं वृत्तं। मुखं प्रतिमुखं गर्भः निर्वहणं सन्धि। 4 अङ्काः। देवगन्धर्वयक्षराक्षस सर्पभूतप्रेतादयः नायकः रौद्रङ्गिरसः। एतस्य विशेषता माया इन्द्रजालसङ्ग्राम। एतस्य उदाहरणं त्रिपुरदाः अस्ति। ईहामृगे मिश्रवृत्तं भवति। मुखं प्रतिमुखं निर्वहणं सन्धि भवति। 4 अङ्काः सन्ति। नरः देवाश्च नायक प्रतिनायकौ धीरोदात्तः। एतस्य ईहामृगाङ्कः नायकः अस्ति। रौद्र शृङ्गाराभासश्च रसः। दिव्यस्त्री अपहरणम् एतस्य विशेषता तथा च कुसुमशेखरविजयः एतस्य उदाहरणम् अस्ति। अङ्के ख्यातं वृत्तं। मुखं निर्वहणं सन्धि। 4 अङ्काः। प्रकृताः नराः एतस्य नायकः। करुणरसः अङ्कान्तर्गते भवति। बहुस्त्रीरोदनम् एतस्य विशेषता तथा च शर्मिष्ठा ययाति एतस्य उदाहरणम् अस्ति। वीथि कल्पितं वृत्तं। मुखं निर्वहणं सन्धि। 1 अङ्कः। एकमात्रः धीरललितः एतस्य नायकः। शृङ्गारः रसः। आकाशं भासितम् एतस्य विशेषता तथा च लीलावती एतस्य उदाहरणम् अस्ति। प्रहसने कल्पितं निन्दचरितं वृत्तं। मुखं निर्वहणं सन्धि। 1 अङ्कः। धृष्टनायकः हास्यरसः। एतस्य विशेषता लास्याङ्गानि तथा च एतस्य उदाहरणं धूर्तचरितम् अस्ति। धन्यवादः।